द्विसप्ततितमं दशकं 72 अक्रूरागमनम्। कंसोऽथ नारदगिरा व्रजवासिनं त्वाम् आकर्ण्य दीर्णहृदयः स हि गान्धिनेयम् आहूय कार्मुकमखच्चलतो भवन्तम् आनेतुमेन महिनो दहिनाथशायिन् अक्रूर एष भवदङ्घ्रिपरश्चिराय त्वद्दर्शनाक्षममनाः क्षितिपालभीत्या तस्याज्ञयैव पुनरीक्षितुमुद्यतस्त्वाम् आनन्दभारमतिभूरितरं बभार सोऽयं रथेन सुकृती भवतो निवासम् गच्छन् मनोरथगणान् स्त्वयि धार्यमाणान् आस्वादयन् मुहुरपाय भयेन दैवम् सम्प्रार्थयन् पतिन किञ्चिदपि व्यजानात् द्रक्ष्यामि वेदशतगीतगतिं पुमांसम् स्प्रक्ष्यामि किं स्विदपि नाम परिष्वजेयम् किं वक्ष्यते स खलु मां क्वनु वीक्षितः स्यात् इत्थं निनाय स भवन्मयमेव मार्गम् भूयः क्रमादभिविशन् भवदङ्घ्रिपूतम् बृन्दावनं हरविरिञ्च सुराभिवन्द्यम् आनन्दमग्न इव लग्न इव प्रमोहे किं किं दशान्तरमवापन पङ्कजाक्ष पश्यन्न वन्दत भवद्विहृतिस्थलानि पांसुष्वेष्टत भवच्चरणाङ्कितेषु किं ब्रूमहे बहुजना हि तदापि जाताः एवं तु भक्तितरला विरलाः परात्मन् सायं स गोपभवनानि भवच्चरित्र गीतामृतप्रसृतकर्णरसायनानि पश्यन् प्रमोदसरितेव किलोह्यमानः गच्छन् भवद्भवनसन्निधिमन्वयासीत् तावद्ददर्श पशुदोहविलोकलोकम् भक्तोत्तमागतिमिव प्रतिपालयन्तम् भूमन् भवन्तमयमग्रजवन्तमन्तः ब्रह्मानुभूतिरससिन्धुमिवोध्वमन्तम् सायन्तनाप्लवविशेषविविक्तगात्रौ द्वौ पीतनीलरुचिराम्बरलोभनीयौ नातिप्रपञ्चधृतभूषणचारुवेषौ मन्दस्मितार्द्रवदनौ स युवां ददर्श दूराद्रतात् समवरुह्य नमन्तमेनम् उत्थाप्य भक्तकुलमौलिमथोपगूहन् हर्षान्विताक्षरगिरा कुशलानुयोगी पाणिं प्रगृह्य सबलोत गृहन्निनेथ नन्देन साकममितादरमर्चयित्वा तं यादवं तदुदितां निशमय्यवार्तां गोपेषु भूपतिनिदेशकथां निवेद्य नानाकथाभिरिहतेन निशामनैषीः चन्द्रागृहे किमुत चन्द्रभगागृहेनु राधागृहेनु भवने किमु मैत्रविन्दे धूर्तो विलम्बत इति प्रमदाभिरुच्चैः आशङ्कितो निशिमरुत्पुरनाथपायाः सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द श्रीगुरुवायूरप्पा शरणं श्रीहरये नमः।